जय श्री महाकाल मेरे प्रिय मित्रों आप सभी का स्वागत है हमारे यूट्यूब चैनल पंडित अभिषेक जी ओम शिव पंचाक्षर स्त्रोत्र ओम नागेन्द्र हा त्रिलोचनाय अस्मागा तस्म नकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचर्चिताय नन्देश्वरप्रमथनाथमहेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय ॐ शिवाय गौरीवदनाब्जवृन्द शौर्याय दक्षाध्वरनाशिकाय श्रीनीलकण्ठाय भृगवध्वजाय तस्मै शिकाराय नमः शिवाय ॐ वशेष्ठकुम्भोद्धवगौतमार्य मुनीन्द्रदेवार्जितशेखराय चन्दार्गवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय ॐ गच्छस्वरूपाय जटाधराय निरागहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय ॐ पञ्चाक्षरमिदं स्तोत्रं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते